जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्रचन्द्राय परमात्मने। कदा योगी कदा भोगी कदा नग्नपिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः। वाराणसीपुरस्नायी कोल्हापुरजपादरः माहुरीपुरभिक्षाशी सह्यशायी दिगम्बरः। इन्द्रनीलसामाकार चन्द्रकान्तिसमुद्युतिः वैडूर्यसदृशस्फूर्ति चलत्किञ्चिज्जटाधरः। स्निग्धधावल्ययुक्ताक्षोऽत्यन्तनीलकनीनिकः भ्रूवक्षश्मश्रुनीलाङ्कशशाङ्कसदृशाननः। हासनिर्जितनीहारः कण्ठनिर्जितकम्बुकः मांसलासो दीर्घबाहुः पाणिर्निर्जितपल्लवाः। विशालपिनवक्षा।